त्रयोविंशं दशकं 23 चित्रकेतुचरितम्। प्राचेतसस्तु भगवन्नपरो हि दक्षः त्वत्सेवनं व्यथितसर्गविवृद्धिकामः आविर्बभूवि ततदा लसदष्टबाहुः तस्मै वरं ददितताञ्च वधूमसिग्नीम् तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये समुमोच शापम् भक्तोत्तमस्त्रिशिरनुग्रहमेव मेने षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजापयतीन्द्रमाजौ देव त्वदीयमहिमा खलु सर्वजैत्रः प्राक्षूरसेन विषये किल चित्रकेतुः पुत्राग्रहे नृपतिरङ्गिरसप्रभावात् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्यदवशस्तव माययासौ तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवम् कस्यास्मि पुत्र इति तस्य गिरा विमोहम् त्यक्त्वा त्वदर्चनविधौ नृपतिं न्ययुङ्क्त स्तोत्रं च मन्त्रमपि नारदतोऽथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां सहि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन्वभजत् भवन्तम् तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्नचिरतो नुतिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात त्वद्भक्तमौलिरथसोऽपि च लक्षलक्षम् वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं चचार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरूप्य गिरिमाप्य महत्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नु मयाभिषेपे निःसम्भ्रमस्त्वयमयाचितशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनैः समरे विचित्रम् शत्रोरपि भ्रममपास्य गतः पदं ते त्वत्सेवनेन दितिरिन्द्रवदोद्यतापि तान् प्रत्युदेन्द्रसुहृदो मरुतोऽभिलेभे दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमवमां पवनालयेश सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्री गुरुवायूरप्पा शरणं श्री हरये नमः।